आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे शिवतमोरुषस्तस्य भाजयते हनः सुधीरिव मातरः तस्मारङ्गमामभोजस्य क्षया जतिम्वथा आपो जनयथातनः आप्यायस्व समेतते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे दधिक्रावण्णोऽकारसञ्जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगुंसितारिषत् शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सभितोत्पुनात्वच्छिद्रेण वसो सूर्यस्य रश्मिभिः घृतम् मिमिक्षिरे घृतमस्य योनिर्घृते श्रितो घृतमुवस्य धाम अनुष्वधमावहमादयस्व स्वाहा कृतम् वृषभवक्ष्य हव्यम् मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्वार्थिभगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः दानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुम् हिरण्यम् अभ्यः संहोतममृतम् प्रजासो तत्संहरन्नुत्तरतो निधाय अधिप्रयच्छन्दुरितिन्दरेयम् स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवेतुना स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाङ्गदाभ्यः याः फलिनेर्या अफला पुष्पायाश्च बृहस्पतिप्रसूताः स्थानो मुञ्चन्वगुंहसः अपहितो मृत्युरमृतन्न आगन्वैव स्वतो नो प्रसादं सुब्रह्मण्यस्वामी वनस्पतेरिवाभिनश्येयतागुं रयः सततान्नश्य चेपते परं मृत्योऽनुपरेः पन्थायस्ते स्मैतरो देवयानात् चक्षुष्पते शृण्वते ते प्रवेमिमानः प्रजागुं रेरिशोमोत वीरान् वातं प्राणं मनसान्वारभामहे प्रजापतियो भुवनस्य गोपाः जनो मृत्योस्त्रायतां तात्त्वगुंहसोऽद्योक्त्यैवाजरामशीमहि सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्कुमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्तेऽस्तु तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो निघृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुक् अग्निर्विभ्राष्टिवसनः वायुश्वेतसि गद्रुकः संवत्सरो विशोवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योऽगुं सुब्रह्मण्योऽगुं सुब्रह्मण्यो देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् ओष्णो हस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसा याभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् ओष्णो हस्ताभ्याम् सरस्वत्यै भैषज्येन वीर्यायान्नाद्यायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् ओष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियैषसे बलायाभिषिञ्चामि अर्यमणम् बृहस्पतिमिन्द्रम् दानाय चोदय वाचं विष्णुगुं सरस्वतीगुं सवितारम् च वाजिनम् सोमगुं राजानम् वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगुं सूर्यम् ब्रह्माणम् च देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् वाचो यन्तुर्यन्त्रेणाग्नेस्त्वा बृहस्पतेस्त्वा साम्राज्येनाभिषिञ्चामि
तच्छय्योरावृणीमहे स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे सञ्जदुष्पदे शिव आंजनेय ओम स्कंदाय नमः गुहाय नमः षण्मुखाय नमः फालनेत्रसुताय नमः प्रभवे नमः पिंगलाय नमः सूनवे नमः शिखवाहाय नमः द्विषड्भुजाय नमः द्विषण्नेत्राय नमः शक्तिधराय नमः ऋषिदाशप्रभञ्जनाय नमः तारकासुरसंहारिणे नमः रक्षोबलविमर्दनाय नमः मत्ताय नमः प्रमत्ताय नमः उन्मत्ताय नमः सुरसैन्यसुरक्षकाय नमः देवसेनापतये नमः प्राज्ञाय नमः कृपालवे नमः भक्तवत्सलाय नमः उमासुताय नमः कुमाराय नमः क्रौञ्चदारणाय नमः सेनान्ये नमः अग्निजन्मने नमः विशाखाय नमः शिवस्वामिने नमः गणस्वामिने नमः सर्वस्वामिने नमः सनातनाय नमः अनन्तशक्तये नमः क्षोभ्याय नमः पार्वती प्रियनन्दनाय नमः गंगासुताय नमः शरोद्भूताय नमः आहूताय नमः पावकात्मजाय नमः जृम्भाय नमः प्रजृम्भाय नमः उज्जृम्भाय नमः कमलासन संस्तुताय नमः एकवर्णाय नमः द्विवर्णाय नमः त्रिवर्णाय नमः सुमनोहराय चतुर्वर्णाय नमः पंचवर्णाय नमः प्रजापतये नमः अहस्पतये नमः अग्निगर्भाय नमः शमीगर्भाय नमः विश्वरेतसे नमः सुरार्घ्ने नमः हरिद्वर्णाय नमः शुभकराय नमः वटवे नमः वटुवेशभृते नमः पूष्णे नमः गभस्तये नमः गहनाय नमः चंद्रवर्णाय नमः कलाधराय नमः मायाधराय नमः महामायिने नमः कैवल्याय नमः शंकरात्मजाय नमः विश्वयोनये नमः अमेयात्मने नमः तेजोनिधये नमः अनामयाय नमः परमेष्ठिने नमः परस्मै ब्रह्मणे नमः वेदगर्भाय नमः विराट्सुताय नमः पुलिन्दकन्याभर्त्रे नमः महासारस्वतावृताय नमः आश्रिताखिलदात्रे नमः चोरघ्नाय नमः रोगनाशनाय नमः अनन्तमूर्तये नमः आनन्दाय नमः शिखण्डीकृतकेतनाय नमः डम्भाय नमः परमडम्भाय नमः महाडम्भाय नमः विशाखपये नमः कारणोपात्तदेहाय नमः कारणातीतविग्रहाय नमः अनीश्वराय नमः अमृताय नमः प्राणाय नमः